सर्वेभ्यः नमस्काराः। संस्कृतभारत्याः शङ्करपुरभागस्य संस्कृतसप्ताहकार्यक्रमः अद्य प्रचलन् अस्ति। अद्य श्रावणपूर्णिमा। सर्वकारेण घोषितं श्रावणपूर्णिमादिनं विश्वसंस्कृतदिनम् इति। तदर्थं वयं महता उत्साहेन संस्कृतदिनम् आचरन्तः स्मः। कार्यक्रमार्थम् अध्यक्षरूपेण श्रीमती त्रिपुरा भगिनी आगता अस्ति। श्रीमती त्रिपुरा भगिनी पूर्वम् अध्यापिकारूपेण कार्यं कृत्वा इदानीं शङ्करपुरभागस्य अध्यक्षरूपेण संस्कृतकार्यं कुर्वती अस्ति। संस्कृतोत्साहिनीं संस्कृतानुरागिणीं श्रीमती त्रिपुरा भगिनीं कार्यक्रमार्थं हार्दं स्वागतम्। मुख्य अतिथिरूपेण आगताः सन्ति श्रीमान् सूर्य हेब्बार महोदयाः। संस्कृतभारती अक्षरे परियोजना सहायकरूपेण कार्यं कुर्वन्तः सन्ति एते महाभागाः। शास्त्री आचार्य एमए पदवीं शृङ्गेर्याम् अधीत्य अष्टावधानम् अपि अधीतवन्तः। अष्टावधानगुरुः डॉक्टर रामकृष्ण पेजतायः। श्रीमान् सूर्य हेब्बार महोदयाः शृङ्गेरी, उल्लाला, बनवासी, बेंगळूरु एवं बहुषु नगरेषु अष्टावधान कार्यक्रमं प्रदर्शितवन्तः सन्ति। अस्माकं कार्यक्रमार्थं सूर्य हेब्बार महोदयान् सहर्षं स्वागतं व्याहरामि। संस्कृतस्य प्रसाराय प्रचाराय संस्कृतभारती अत्यन्तं महत्वपूर्णा योजनाः कृतवती। तासु बालकेन्द्रं, सम्भाषणशिबिरं, युवभारती, मातृमेलनम् एवं जनानां मुखात् संस्कृतं वाचयितुं प्रयासं कुर्वती अस्ति। अस्मिन् शुभ अवसरे शङ्करपुरभागस्य प्रमुखाः बालानां कृते कांश्चन स्पर्धाः आयोजिताः सन्ति। तासु भगवद्गीता, श्लोकाः, पाकप्रवीण स्पर्धाः समाप्ताः। इतोपि चित्रलेखनं, संस्कृतप्रबन्धः वाचनं, रसप्रश्नाः, संस्कृतलघुसम्भाषणं च वर्तते। अस्मिन् शुभ अवसरे संस्कृतभारत्याः कार्यकर्तृभ्यः, छात्रेभ्यः, पोषकेभ्यः, शिक्षकेभ्यः, संस्कृतानुरागिणः ये सन्ति तेभ्यः स्वागतं व्याहरामः। अस्माकं कार्ये विघ्नाः मा भवन्तु इति कारणतः प्रथमं वेदघोषतः आरम्भं कुर्मः। वेदघोषं करोति डॉक्टर तिरुमला महोदयः। वदतु संस्कृतं, जयतु भारतम्। ॐ भद्रं कर्णेभिः शृणुयाम देवाः, भद्रं पश्येमाक्षभिर्यजत्राः, स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः, व्यशेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। ॐ सहना भवतु, सहनौ भुनक्तु, सह वीर्यङ्करवावहै, तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। नमो अस्त्वग्नये नमः पृथिव्यै, नमो ओषधीभ्यः, नमो वाचे, नमो वाचस्पतये, नमो विष्णवे बृहते करोमि। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ। इदानीं प्रार्थना गीतं गायति कुमारी भूमि सागर। नमो भगवती ते सरस्वती, वन्दे तव पदयुगलम्।
नमो भगवति हे सरस्वती वन्दे तव पदयुगलम् वेद्यां बुद्धिं वितनुभारती वेद्यां बुद्धिं वितनुभारती चित्तं कारय मम विमलम् चित्तं कारय मम विमलम् नमो भगवति हे सरस्वती वन्दे तव पदयुगलम् वीणावादिनि शुभमतिदायिनि वीणावादिनि शुभमतिदायिनि पुस्तकहस्ते देवनुते वर्णज्ञानं सकलनिदानं वर्णज्ञानं सकलनिदानं सन्निहितं कुरु मम चित्ते सन्निहितं कुरु मम चित्ते नमो भगवति हे सरस्वती वन्दे तव पदयुगलम् हंसवाहिनी ब्रह्मवाहिनी हंसवाहिनी ब्रह्मवाहिनी करुणापूर्णा भववरदे मञ्जुलहासिनी नाट्यविलासिनी मञ्जुलहासिनी नाट्यविलासिनी लास्यं कुरु मम रसनाग्रे हास्यं कुरु मम रसनाग्रे नमो भगवति हे सरस्वती वन्दे तव पदयुगलम् नमो भगवति हे सरस्वती वन्दे तव पदयुगलम् वन्दे तव पदयुगलम् वन्दे तव पदयुगलम् वन्दे तव पदयुगलम् धन्यवादः। मंगला भगिनी म्यूट अभवत्। इदानीं त्रिपुरा भगिनी वदति वा अथवा महोदयः? हरि ओम्। त्रिपुरा भगिनी इतोपि न प्रविष्टवती, अतः सूर्यमहोदयं प्रार्थयामः। अस्तु। इदानीं सूर्यहब्बार् महोदयं प्रार्थये अस्मान् उद्दिश्य प्रेरणादायकवाक्यानि वदतु। सर्वेभ्यः नमस्काराः। पुनश्च संस्कृतोत्सवस्य शुभाशयाः। संस्कृतोत्सवस्य शुभ अवसरे भवतः सर्वान् उद्दिश्य संस्कृतविषये कानिचन वचनानि वक्तव्यानि इति निवेदनम् आसीत्। अतः अत्र अहम् उपस्थितः अस्मि। अत्र संस्कृतविषये बहुधा बहुविधं वयं शृण्वन्तः भवामः। तदपि अद्य संस्कृतोत्सवः अस्ति। अयं संस्कृतसप्ताहः अस्ति इति कारणतः संस्कृतसप्ताहविषये अथवा
संस्कृतस्य विषये बहुविध विचारान् वयं शृण्वन्तः भवामः। अतः तद् परित्यज्य साक्षात् संस्कृतस्य अन्तः एव प्रविश्य कांश्चन अंशान् वक्तुम् अहम् इदानीम् इच्छामि। संस्कृतोत्सवः किमर्थम् आचर्यते इति द्वित्रवाक्यैः आदौ वदामि। संस्कृतस्य किञ्चन प्रसिद्धं श्लोकम् अहं वदन् आसम्। अगजानन पद्मार्कं गजानन महर्निशम् अनेकदन्तं भक्तानाम् एकदन्तम् उपास्महे इति सः श्लोकः। तस्य श्लोकस्य तात्पर्यं यदि वयम् अवलोकयामः तर्हि बहु आनन्दः भवति। यतोहि श्लोके विरोधः अस्ति इव भासते। कथम्? अगजानन पद्मार्कम्, अगज इति अस्ति, पुनः तत्र गज इति अस्ति। यः अगजः अस्ति सः गजः भवितुं न शक्नोति। कथं समानव्यक्तिः अगजः अपि भवति गजः अपि भवति इति सन्देहः। एवं सन्देहे सति अगजानन पद्मार्कम् इत्यस्य अर्थः एवं करणीयः। अगः इत्युक्ते पर्वतः, अगजा इत्युक्ते पर्वते जाता इत्युक्ते पर्वतस्य पुत्री पार्वती। अगजायाः आननम्, आननम् इत्युक्ते मुखम्। अगजायाः आननस्य आननम् एव पद्मम्, तस्याः मुखम् एव पद्मम् इत्युक्ते कमलम् अस्ति। इदानीं किम् अभवत्? पार्वत्याः मुखकमलम् इत्यस्य अर्थः अगजानन पद्म इति पर्यन्तम्। तस्य अर्कः, अर्कः इत्युक्ते सूर्यः, तस्य सूर्यरूपः कः? गणपतिः। किमर्थम्? यदा सूर्योदयः भवति तदानीं पद्मं विकसति इति कारणतः अगजायाः आनन पद्मस्य अर्कः इत्युक्ते सूर्यः भवति गणेशः इति कृत्वा सः अगजानन पद्मार्कः। तात्पर्यं किं? पार्वत्याः आनन्दम् अथवा हासं जनयति गणपतिः इति। सः गजाननः इत्यत्र पुनः व्याख्यानं न आवश्यकम्। सः गजाननः एव। तम् अहर्निशं स्मरामि इति कविः अत्र वदति। तं कं? गणेशं गजाननम् अहर्निशं स्मरामि। गजाननः कीदृशः? अनेकदन्तम् एकदन्तम् इत्यपि अस्ति। गणेशः किं करोति? अनेकं ददाति इति अनेकदः। अनेके दन्ताः सन्ति इति कारणतः सः अनेकदः नास्ति, सः अनेकं ददाति इति कारणतः अनेकदः। तादृशः अनेकदः गणेशः पुनः एकदन्तः। एकदन्तः किमर्थम् इत्युक्ते तस्य एकः एव दन्तः अस्ति इति कारणतः तस्य एकदन्तः इति नाम उच्यते। एवम् अनेकदन्तं भक्तानाम् एकदन्तम् उपास्महे इत्यस्य अर्थः एवं भवति। इति वयं ज्ञातवन्तः। गणेशस्य प्रार्थना अभवत्। एतादृशाः श्लोकाः संस्कृतसाहित्ये बहवः सन्ति। तान् वयं कतिचन श्लोकान्, अत्र समयः बहु न वर्तते इति कारणतः कतिचन श्लोकान् पश्यामः। तदनन्तरं संस्कृतविषये अद्यत्वे किं किं कार्यं चलति इत्यपि वयं द्रष्टुं शक्नुमः। अस्तु, इदानीं एतादृशः गणेशः अस्माकं मङ्गलं करोतु इति समाप्तम्। एकं श्लोकम् अहं वदामि। पित्रा चाज्ञापितं पुत्र लेखं लिख ममाज्ञया न तेन लिखितो लेखः पितुराज्ञा न लङ्घिता इति श्लोकः। अत्रापि विरोधः अस्ति। सरलः श्लोकः, पुनः बहु व्याख्यानं न आवश्यकम्। पित्रा आज्ञापितं, किमिति आज्ञापितं? हे पुत्र मम आज्ञया लेखं लिख इति। न तेन लिखितो लेखः, तेन इत्युक्ते पुत्रेण न लिखितः, परन्तु पितुराज्ञा न लङ्घिता इत्यस्य अर्थः पितुः आज्ञापालनमपि कृतवान्, लेखमपि न लिखितवान् इति। तत् कथं भवति? तस्य उत्तरं तत्रैव अस्ति। एतादृशाः गर्भितश्लोकाः इति वदामः। एतादृशान् प्रश्नः अपि तत्रैव भवति, उत्तरमपि तत्रैव भवति। न तेन लिखितो लेखः इत्यत्र
नतेन लिखितो लेखः इति पदच्छेदः करणीयः। नतेन इत्युक्ते अवनत, अस्तु अहं कार्यं करोमि इति एवं नमनं कृतवान्, तेन लेखः लिखितः, पितुराज्ञा न लङ्घिता, पितुः आज्ञा अपि तेन न लङ्घिता अस्ति इति एवं विरोधपरिहारः अपि जातः। संस्कृते एतादृशं सुन्दराणि सुभाषितानि वा अथवा सुन्दराः विषयाः वा सन्ति, केवलं पूजाविषयः, भगवतः विषयः, वेदान्तविषयः एव नास्ति इति प्रतिपादयितुम् अहं वदन् अस्मि। यतोहि वेदान्तम् अवगन्तुम् अथवा अधिगन्तुं बहु श्रमः आवश्यकः। एवमेव वेदान्तस्य अधिगमनं न भवति। तर्हि संस्कृतम् अस्माकं न इति अस्माभिः न त्यक्तव्यम्। एतादृशाः सरलाः सरसाः अपि विचाराः बहवः विद्यन्ते इति वयम् एतेन ज्ञातुं शक्नुमः। अस्तु, अग्रे एकम् एतादृशं श्लोकम् उक्त्वा अग्रिम अंशं प्रति गच्छामि। एकं श्लोकं वदामि, शृण्वन्तु। खचरस्य सुतस्य सुतः खचरः, खचरी जननी न पिता खचरः, खचरस्य सुतेन हतः खचरः, खचरी परिरोदति हा खचर इति। अत्र खचर इति शब्दः बहुवारं प्रयुक्तः। संस्कृतस्य एतदपि वैशिष्ट्यम् अस्ति, प्रायः 90% शब्दानां वयं व्युत्पत्तिं वक्तुं शक्नुमः। व्युत्पत्तिः इत्युक्ते कः धातुः अस्ति, मूलक्रियापदं किं, शब्दस्य अर्थः कः। एकैकम् अक्षरम् एवं विभजनं कुर्मः चेत् सर्वं वयम् अवगन्तुं शक्नुमः। खचरः इति शब्दः तादृशः अस्ति। खे, खम् इत्युक्ते आकाशः, खचरः इत्युक्ते खे चरति इति खचरः। अतः खचर शब्दस्य उपयोगः अत्र कृतः। खे इत्युक्ते आकाश, आकाशे बहुविध वस्तूनि चरन्ति, बहुविध जनाः चरन्ति, बहुविध देवाः च चरन्ति। आदौ खचरस्य सुतस्य सुतः खचरः इति उक्तम्। अत्र खचर शब्दस्य अर्थः वायुः इति। खचरस्य सुतः, वायोः सुतः, वायोः सुतस्य सुतः। वायोः सुतः कः? प्रायेण प्रसिद्धौ द्वौ एव, एकः आञ्जनेयः, एकः भीमः। आञ्जनेयस्य तु विवाहः न जातः, भीमः एव, अतः खचरस्य सुतः, सुतः यस्य अस्ति भीमस्य एव अस्ति, अतः भीमस्य सुतः घटोत्कचः। सः अपि खचरः अस्ति। कथं? राक्षसाः आकाशे चरन्ति, भूमौ न चरन्ति। ते राक्षसाः आकाशे चरन्ति इति कृत्वा सः अपि खचरः अस्ति। एवं खचरस्य सुतस्य सुतो खचरः, भीमस्य पुत्रः घटोत्कचः इति उक्तम्। अग्रे किमस्ति? खचरी जननी न पिता खचरः। घटोत्कचस्य माता का? घटोत्कचस्य माता हिडिम्बा। सा हिडिम्बा खचरी अस्ति। खचरी इत्युक्ते राक्षसी अस्ति, परन्तु पिता खचरः न। पिता खचरः वा? पिता खचरः न, पिता सामान्यः जनः अस्ति। इत्युक्ते भीमसेनः पिता, भीमसेनः राक्षसः नास्ति इति एतेन उक्तम्। खचरी जननी न पिता खचरः, खचरस्य सुतेन हतः खचरः इति अग्रिमम्। ये महाभारतं वयं पठितवन्तः जानीमः। घटोत्कचं कः मारितवान्? कर्णः मारितवान्। कर्णस्य पिता सूर्यः, अतः खचरस्य सुतेन हतः खचरः। खचरस्य सुतः इत्युक्ते सूर्यः, सूर्यः अपि आकाशे खे चरति इति कृत्वा खचरः, तस्य सुतेन हतः, सूर्यस्य पुत्रेण इत्युक्ते कर्णेन हतः खचरः घटोत्कच। खचरी परिरोदति, इदानीं पुत्रः मृतवान् इति कृत्वा सा खचरी, खचरी इत्युक्ते राक्षसी, परिरोदिति, हा खचर, हा खचर, खचर इति हा खचर, हा पुत्र इति रोदनं करोति इत्येवम् एतस्य अर्थः अभवत्। एवम् एकेनैव खचर
शब्देन एव वयं बहुविध अर्थान् गृहीतवन्तः। एतादृशाः अनेके श्लोकाः संस्कृतवाङ्मये सन्ति। संस्कृतविषये अन्यः एकः आरोपः अस्ति, यथा कन्नडभाषा अस्ति, यथा तमिळुभाषा अस्ति, यदा आङ्ग्लेयाः आगतवन्तः तदानीं वयं किं कृतवन्तः, आङ्ग्लभाषातः अपि पदानि स्वीकृतवन्तः, हिन्दीभाषातः अपि कन्नडे पदानि आगतानि। इदानीं कचेरी इत्यादि पदं पर्शियन् भाषातः आगतम् इति सर्वभाषातः पदानि स्वीकर्तुं शक्नुमः, परन्तु केवलं संस्कृते एतादृश अवसरः नास्ति इति कश्चन आरोपः। एतस्य आरोपस्यापि उत्तरं संस्कृते अस्ति। किम् उत्तरं? यदा निजामराज्ञां शासनम् आसीत्, निजामानां शासनं यदा आसीत् तदानीं ते बहुविध अकार्याणि कुर्वन्ति स्म। यत्र हिन्दूजनाः निवसन्ति तत्र ते बहुविध पीडाः ददति स्म। तासां पीडानां निवारणे हिन्दूजनाः एवं कृतवन्तः, एकं श्लोकं रचितवन्तः। सः श्लोकः अपि हिंदी भाषायुतः अपि अस्ति, संस्कृतपदानि अपि सन्ति। छन्दोबद्धः श्लोकः अस्ति, यथा तुम्हारा जवाना हमारा ग्रहारे, अर्थं पुनः न वदामि अहं, सरलः अस्ति इति कृत्वा, तुम्हारा जवाना हमारा ग्रहारे ददा सदापीह मुश्किल सजा तत्पराते। सजा इति हिंदी पदं, कष्टं यच्छन्ति, अतः सजा तत्पराते। ददातीह मुश्किल सजा तत्पराते इति एवं सजा इत्यपि हिंदी पदं मध्ये संस्कृते योजितम्। हुकुम दीयतां नो हकीं चापि दद्यात्। हुकुम दीयतां, किमिति हुकुम दीयताम्? एवं पीडनं न करणीयम् इति हुकुम दीयताम् इति। हुकुम दीयतां, पुनः हकीमश्च आवश्यकः। हकीमः वैद्यः। ये पीडिताः सन्ति भवतां सेवकानां कारणतः तेषां कृते हकीम एतत् हकीमः इत्युक्ते वैद्यः। हकीं चापि दद्यात् इति सः वदति। हकीं चापि दद्यात्, पुनः किं करणीयम् इति एवं सर्वं हिंदी भाषा मिश्रित संस्कृत भाषाया श्लोकं विरचय्य ते उक्तवन्तः। एवं संस्कृत भाषायाम् अन्य भाषा पदानां प्रवेशः इदानीं न 15 शताब्दकाले एव आसीत् इति वयं ज्ञातुं शक्नुमः। एवं बहुविध विचाराः संस्कृते सन्ति। तर्हि अस्मिन् संस्कृतोत्सव समये संस्कृत निमित्तं वयं यद् कार्यं कुर्वन्तः स्मः तत्र अन्यत् कार्यं किं प्रचलति? संस्कृतं तु प्राचीन भाषा, मृतभाषा इति केषाञ्चन मतं, परन्तु एषा मृतभाषा नास्ति, अमृतभाषा अस्ति। कारणं केवलं प्राचीनकाले एव न, आधुनिके अपि काले संस्कृत भाषा जीवति। संस्कृत भाषया बहुविध विचाराः चलन्ति इत्यस्य एकम् उदाहरणं दातुम् इच्छामि। एकं पद्यं पुनः अहं वदामि, शृण्वन्तु। नानानुयायिनां मान्यं नमामि यमिनाम् इनं नुन्ना माया मयि नूनमनूना येन यामिनी। प्रथमवारं शृण्मः चेत् नकारः अस्ति, यकारः अस्ति, मकारः, न, माया, किम् एतद्? किमपि अवगमनम् एव न भवति इति भासते, परन्तु तथा नास्ति। एतस्य अर्थः अतीव सरलः अस्ति। नानानुयायिनां मान्यं, कस्यचन यतेः वर्णनम् एतत्।
यतिः कीदृशः अस्ति? नानानुयायिनां मान्यः अस्ति। तस्य अनेके अनुयायिनः सन्ति, तेषां मान्यः अस्ति सः यतिः। अतः नानानुयायिनां मान्यं नमामि यमिनाम् इनम्। यमी इत्युक्ते यस्य संयमः भवति सः यमी। इदानीम् अहं शेर् कर्तुं शक्नोमि, शेर् कृत्वा एव तद् श्लोकं दर्शयित्वा एव व्याख्यानं करोमि। नमामि यमिनाम् इनम्। यमी इत्युक्ते ये संयमिनः सन्ति तेषां यजमानः सः। पुनश्च साधुः कीदृशः भवति? मायारूपम् अज्ञानं नाशयति इति वयं सर्वे अपि जानीमः। अतः नुन्ना मायामयी अत्र अस्ति। नुन्ना मायामयी नूनं। नूनम् इत्युक्ते सम्पूर्णरूपेण नुन्ना अनूना येन यामिनी। यामिनी इत्यस्य अर्थः रात्रिः इति। येन रात्रिः नुन्ना सा तादृशी यामिनी एवम् अस्ति इति। एतत् शृण्मः चेत् ये पूर्वकवीनां वाक्यानि अथवा काव्यानि श्रुतवन्तः दृष्टवन्तः, ते किं चिन्तयन्ति? एतद् पूर्वतनकविना केनचित् विरचितं स्यात्, इदानीन्तन आधुनिककविना न स्यात् इति। परन्तु एतस्य पद्यस्य रचयिता अस्ति डॉक्टर शङ्करराजारामन् महोदयः इति। सः मनोवैद्यः अस्ति। पुनश्च एतादृशानि सुन्दराणि बहूनि काव्यानि सः रचितवान्। यथा कालिदासस्य शैली अस्ति, यथा माघस्य शैली अस्ति, यथा भासस्य शैली अस्ति, तया एव शैल्या सः अद्यापि लिखति। अद्यापि अस्माकं मध्ये एव बेङ्गळूरुनगरे एव निवसति, आधुनिककाले अपि अस्ति। एतादृश कवयः अपि अस्माकं क्षेत्रे अद्य सन्ति इति। अस्तु, तर्हि संस्कृतम् अद्यापि अस्ति इति ज्ञातवन्तः, संस्कृते बहुविध विचाराः सन्ति इति ज्ञातवन्तः। एतत् सर्वं भवतु, लोके उत्तमविचाराः बहवः भवन्ति, तान् सर्वान् उत्तमविचारान् वयं ग्रहीतुं न शक्नुमः। अतः संस्कृतं किमर्थम् अस्माभिः पठनीयम् इत्यपि बहूनां प्रश्नः स्यात्। तस्य एतत् उत्तरम् अस्ति। संस्कृतं सर्वेषाम् अस्ति। संस्कृतं सर्वेषाम् अस्ति, यथा एकस्य कस्यचित् नास्ति। एतदेकं श्लोकम् उक्त्वा अहम् अग्रे गच्छामि। भूरिभारभराक्रान्तो बाधति स्कन्ध एष किं, न तथा बाधते स्कन्धो यथा बाधति बाधते इति कश्चन श्लोकः। एकः भारवाहः एतद् उक्तवान्। कश्चन भारवाहः आसीत्, सः भारं वहति स्म। भारवहनसमये तस्य स्वामी पृष्टवान्, किं भवतः स्कन्धः बाधति वा इति। तदानीं सः उक्तवान्, यः भारं वहन् अस्ति सः उक्तवान्, स्कन्धः न बाधति, बाधति इति भवान् यद् प्रयुक्तवान् तद् बाधते, तद् बाधमानम् अस्ति इति। एवं भूरिभारभराक्रान्तो बाधति स्कन्ध एषते इति स्वामिनः प्रश्नः। यः आढ्यः धनाढ्यः अस्ति सः स्वामी अस्ति, तादृशस्य प्रश्नः। न तथा बाधते स्कन्धो यथा बाधति बाधते इति यः निर्धनः अस्ति, कार्यं करोति, तादृशस्य उत्तरं सः अपि तावद् व्याकरणं जानाति स्म इति वयम् एतेन ज्ञातुं शक्नुमः। इत्येवं सर्वेषां भाषा संस्कृतम् आसीत् इत्यस्य एकम् एतत् उदाहरणम्। अपरञ्च बहुविध एतादृशग्रन्थाः लब्धाः यत्र सामान्यजनाः अपि संस्कृतेन व्यवहरन्ति स्म। उदाहरणार्थं शुकसप्ततिः इति ग्रन्थः। तत्र कस्यचित् महाराजस्य वर्णनं वा कस्यचित् महामन्त्रिणः वा महाज्ञानिनः वर्णनं वा नास्ति। सामान्यकृषकस्य वर्णनं, तेषां मध्ये यत् सम्भाषणं चलति स्म तस्य वर्णनं सर्वं संस्कृतभाषया अस्ति। इत्येवं संस्कृतं सर्वेषाम् अस्ति इति। एतद् भारतीयः अहं वदामि चेत् अथवा भारतीयाः वदन्ति चेत् जनाः न विश्वसन्ति। न केवलं भारतीयाः अपि च वैदेशिकाः अपि संस्कृतं पठित्वा संस्कृतस्य माहात्म्यं ज्ञातवन्तः। अपठित्वा कथनं भिन्नं भक्त्या, परन्तु एषः सर् विलियम् जोन्स् महोदयः अस्ति। भवन्तः चित्रं पश्यन्तः सन्ति।
यदि न दृश्यते संस्कृतभारती दक्षिणकर्णाटकम् इत्यत्र पिन् क्रियते चेत् तत् चित्रं दृश्यते। सर्वे अपि एतत् द्रष्टुं शक्नुवन्ति इति चिन्तयामि। संस्कृतम् एतादृशी भाषा अस्ति, ग्रीक भाषा एवं लैटिन् भाषायाः अपेक्षया अधिकं तत्त्वम् अत्र अस्ति, अधिकः सारः अस्ति इति एषः उक्तवान्। तस्य सारम् अहम् उक्तवान् अत्र। एवं तस्य सारम् अहम् अत्र उक्तवान्। अत्र पश्यतु, तद् सः एव उक्तवान्। आङ्ग्ल विकी सोर्स् मध्ये आसीत्, ततः एव अहं कापि कृत्वा अत्र स्थापितवान्। संस्कृत इत्यस्य स्पेलिङ्ग् अपि पश्यतु, तस्यैव वचनम् अहं साक्षात् अत्र उद्धृतवान् अस्मि। सः एतादृशं वदति। पुरातनकाले संस्कृत इति स्पेलिङ्ग् एवं लिख्यते स्म। एषः महोदयः आसीत् 17 शतके, इत्युक्ते 1780 तमे वर्षे अभिज्ञानशाकुन्तलस्य आङ्ग्ल अनुवादं कृतवान्। पैटल् रिङ्ग् इति नाम्ना प्रथमवारम् अभिज्ञानशाकुन्तलस्य आङ्ग्ल अनुवादं कृतवान्। तस्य एतत् कथनम् आसीत्। अपि च संस्कृतभाषायाः अध्ययनेन मातृभाषायाः पोषणं बहु सम्यक् भवति। इदानीं कुवेम्पु महोदयः, अत्र कर्णाटके वयं स्मः इति कारणतः कन्नडस्य किञ्चित् उदाहरामि। कुवेम्पु महोदयः एतद् वदति। पश्यतु, रामायणदर्शनम् इति कन्नडकाव्यं। कन्नडकाव्ये रसनिधिगे धुमुकुवात्मं ताम् एतद् आञ्जनेयस्य वर्णनम्। आञ्जनेयः महेन्द्राचलस्य उपरि स्थित्वा समुद्रं लङ्घयितुम् उद्युक्तः आसीत्। समुद्रलङ्घनार्थम् उद्युक्तः आसीत्। तदानीं हनुमान् कथं दृश्यते स्म? कन्नडभाषया अस्ति इति अहं वदामि इति कारणतः ज्ञायते, यतोहि सर्वसंस्कृतपदानि एव सन्ति। रसनिधिगे धुमुकुवात्मं ताम् रसस्वरूपमं वेत्तु तुम्बिद पुदु अंबुज भवाण्डमं। पश्यतु, अंबुज भवाण्ड संस्कृतपदमेव। भाविसुते इतः परम् अग्रे सर्वं संस्कृतपदमेव। ब्रह्मास्म्य अनुभूतियं शरदि दर्शनं तारकित रात्र्याकाश संदर्शनं तुंग शृंगद तुहिन शैलवन शिव उमा दर्शनं दन्तुर दिगंत चुंबित उदय मेणस्तरवि। मेण् इति एकं कन्नडपदं मध्ये आगतं। रवि दर्शनं वर्षभैरवन रुद्र नटनाटवीय सह्याद्रि दर्शनं बुद्धदेवन महात्यागद तपस्सिद्धि संदर्शनं जन जनद दिन दिनद संसार जीवनद सत्कृतिय कीर्ति कलुषित वागदिह पुण्य दर्शनं सर्व दर्शन जन्य रसके तां प्रतिकण हनुमन विराट रूप संदर्शनम्। कन्नड भाषायामपि एतावन्ति संस्कृत पदानि प्रविष्टानि सन्ति। महाकविः कुवेम्पु महोदयः एवं लिखति। संस्कृत भूयिष्ठम् एतस्य अर्थविवरणम् इदानीं न करोमि, केवलं कन्नड भाषा काव्येषु अपि एवं संस्कृत पदानि भवन्ति इति दर्शयितुम् अहम् एतद् उदाहृतवान्। भवतु, केचन एतदपि वदेयुः, एवं संस्कृत पठनेन मातृभाषायाः हानिः एव भवति खलु, मातृभाषां विस्मरामः खलु वयम् इति। स्थितिः तथा नास्ति। कुवेम्पु महोदयस्य एव अन्यदेकं पद्यं पश्यामः। एतद् शबरी रामस्य लक्ष्मणस्य कृते च परिवेशयति। तादृश सन्दर्भे एतत् पद्यं। नळ नळिप सुळिदळिर कुडिवाळे ಎಂಪಾಸಿ ಗೀಕು ಚಾಪೆಯ ಮಣೆಗಳಂ ಕುಳಿತು ಕೊಳಲಿಕ್ಕಿ ಪಸುರ್ದೊಣ್ಣೆಗಳಲ್ಲಿ ತಿಳಿ ನೀರ್ಗಳಂ ಜೇನ್ತುಪ್ಪಮಂ ತಂದಿಟ್ಟು ನೂಲೆಗೆಣಸಂ ಬಾಳೆವಣ್ಗಳಂ ಹಣ್ಣು ಹಂಪಲ್ಗಳಂ ಸೌತೆ ಪಚ್ಚಡಿಗಳಂ ಮಣಿಹೆಂಬೆಯಂ ಮತ್ತೆ ಹಚ್ಚನಕ್ಕಿಯ ಬೆಚ್ಚನನ್ನಮಂ ಮೊಸರುಮಂ ಬೆಲ್ಲಮಂ ಬೆಣ್ಣೆಯಂ ಬಡಿಸಿ ಸವಿ ನುಡಿ ನುಡಿಸಿ ಮುಗುಳು ನಗು ತಿಂತೆಂದಳು इति अस्ति। अत्र संस्कृत पदं कुत्र अस्ति? तावत् संस्कृतेन यथा सुन्दरतया लेखितुं शक्नोति कुवेम्पु महोदयः, सः एतादृशं सुन्दरं कन्नडमपि लेखितुं शक्नोति। अतः मातृभाषायाः हानिः कदापि संस्कृत अध्ययनेन न भवति इत्यस्य एतद् एकम् उदाहरणम्। एवं विभिन्न भाषायां ये महाकवयः सन्ति तेषां काव्यानि अवलोकयामः चेत् बहूनि उदाहरणानि लभेरन्। अस्तु, वयम् अग्रे गच्छामः। एवं मातृभाषायाः पोषणार्थमपि संस्कृतं सहकरोति। मातृभाषायाः हानिः सर्वथा न भवति इति तु स्पष्टम्। अद्यत्वे किं किं संस्कृतकार्यं चलत् अस्ति इति वयं किञ्चित् अवलोकयामः। अत्र संस्कृतभारत्याः
कार्याणि तु वयं जानीमः एव, प्रायः अधिकजनाः अत्र संस्कृतभारत्याः कार्यकर्तारः स्मः इति कारणतः। सम्भाषणशिबिरं, साप्ताहिकमेलनं, पत्रालयद्वारा संस्कृतं, बालकेन्द्रं, मातृमेलनं, सम्भाषणसन्देशः, प्रशिक्षणवर्गः, एतादृश बहुविधकार्याणि संस्कृतसम्बद्धानि चलन्ति सन्ति, सर्वदा निरन्तररूपेण चलन्ति च। एवं संस्कृतसम्मेलनानि एतादृशानि। एतस्य विषये अधिकविवरणं मास्तु। संस्कृतभारतीम् अतिरिच्य अन्ये अपि युवानः अथवा अन्यक्षेत्रे विद्यमानः अपि संस्कृतकार्यं कर्तुम् अग्रे आगच्छन्तः सन्ति। तस्य समग्रस्य ज्ञानं मम नास्ति, यतोहि अहं सर्वज्ञः न अस्मि। कतिचन कार्याणि संस्कृतक्षेत्रे यत् चलति तदहं वक्तुं प्रयासं करोमि। एतत् पद्यं तु मया उदाहृतम्। अद्यत्वेपि एतादृश संस्कृतकाव्यानि लिखन्ति, संस्कृतस्य प्रौढसंस्कृतस्य एतद् कर्तुं, काव्यरचनां कर्तुम् एते शक्नुवन्ति इति। एकः चवैतुहि गणः इति फेस्बुक् मध्ये अस्ति। अधिकरूपेण यथा मीम्स् वयं द्रष्टुं शक्नुमः। मीम्स् आङ्ग्लभाषया भवन्ति, कन्नडभाषया भवन्ति, कुत्रचित् प्रादेशिकभाषया अपि इदानीं मीम्स् निर्मान्तः सन्ति। तादृशानि सुन्दराणि मीम्स् संस्कृतभाषया अपि इदानीं निर्माणं, तादृशानां मीम्स् निर्माणं चलति। चवैतुहि इति वाट्सप् गणः। भवन्तः गत्वा अत्र चवैतुहि इति अहं यथा लिखितवान् तथा कृत्वा पश्यन्ति चेत् द्रष्टुं शक्नुवन्ति। अत्र एकं सुन्दरं मीम् अस्ति, पश्यतु। यावन्ति संस्कृतपुस्तकानि अस्मत् सविधे सन्ति इत्युक्ते ऐस्बर्ग् अस्ति, तत्र हिमखण्डः, उपरि यावत् दृश्यते किञ्चिदेव अस्ति, तावदेव संस्कृतपुस्तकानि अस्माकं सविधे सन्ति। यावन्ति संस्कृतपुस्तकानि नलन्दा विश्वविद्यालये ज्वालितानि नलन्दा विश्वविद्यालये ज्वालितानि पुस्तकानि अधिकानि सन्ति इत्यस्य मीम् एकं चित्रं स्वीकृत्य सुन्दरतया निर्मितवन्तः। एतादृश गम्भीरविषये एव न अग्रिमं मीम् पश्यामः। अत्र पश्यतु, कठिनम्, अतिकठिनम्, असम्भवम् इति अस्ति। सम्यक् अवगम्यते चेत् किञ्चित् जूम् कुर्वन्तु। हस्ते एतादृशम् अङ्गुलीस्थापनं कठिनम् इति वदति। अतिकठिनं किम्? एतादृशम् अङ्गुलीस्थापनम्। असम्भवम् इत्यत्र किं लिखितवन्तः, किं चित्रं दत्तं? यत् चित्रं दत्तं भवन्तः सर्वेपि अवगतवन्तः, एतत्तु असम्भवम् इति। एवम् एतादृश हास्यजनक मीम्स् अपि संस्कृतभाषया आगच्छन्ति सन्ति। शास्त्रसम्बद्ध मीम्स् अपि ते कुर्वन्तः सन्ति। तस्य अत्र सर्वेषाम् अवगमनं न भवेत् इति कारणतः दर्शनं मया न कृतम्। एतदेकं संस्कृतवाल् इति, यथा फेस्बुक् इत्यादि सामाजिकजालपुटम् अस्ति, तद्वद् संस्कृतयुवकैः एतत् संस्कृतवाल् निर्मितं। संस्कृतजनाः सर्वे एकत्रिताः भवेयुः, संस्कृतविषये अत्र वयं प्रस्तुतिं कुर्मः इत्यादिकं तेषां चित्ते अस्ति, मनसि अस्ति। अत्र अधिकं वक्तव्यं किमपि नास्ति। यथा फेस्बुक् मध्ये वयं लागिन् कुर्मः तथा अत्रापि लागिन् करणीयम्। तदनन्तरम् एकैकम् अस्माकं पोस्ट् स्थापयितुं शक्नुमः। अन्ये यद् पोस्ट् कृतवन्तः तद् स्थापयितुं शक्नुमः। सम्पूर्णरूपेण फेस्बुक् मध्ये चेत् इतरविषयाः अधिकाः भवन्ति, ट्विटर् मध्ये अपि इतरविषयाः, इन्स्टाग्राम् मध्ये वैयक्तिकविषयाः अधिकाः भवन्ति। एतत् सर्वं निवार्य केवल संस्कृतविषयाः संस्कृतज्ञानां मध्ये बहु सम्यक्तया प्रसारिताः भवेयुः इति कृत्वा तादृशमेव एकम् इंटरफेस निर्माय भवतां कृते दत्तम् अस्ति। अत्र संस्कृतवाल् इत्यत्र भवन्तः प्रवेष्टुं शक्नुवन्ति। नाट्यभारती इति अन्यदेकं युवभिः कृतम् अस्ति। नाट्यशास्त्रं संस्कृते बहवः पठन्ति। ये MA कृतवन्तः ते तु नाट्यशास्त्रस्य किञ्चित् भागं पठित्वा परीक्षां लिखित्वा तद् विस्मरन्ति। पुनः नाट्यशास्त्रं प्रति प्रवेशः तेषां न भवति। परन्तु पारम्परिकरूपेण संस्कृतनाटकानां प्रदर्शनं यथा आसीत् तथा करणीयम् इति कृत्वा नाट्यभारती इति काचित् संस्था, यूनां संस्था अस्ति एषा अपि, ते यूट्यूब् मध्ये विविधनाटकानि प्राचीन रंगमञ्चे यथा प्रदर्शितानि भवन्ति स्म तादृशानि एव किञ्चित् आधुनिक उपकरणानि उपयुज्य कुर्वन्तः सन्ति। इदानीं 6 दिनाङ्के तेषाम् एकं द्यूतम् इति वीडियो आगच्छति। राजशेखर विरचित बालभारतस्य द्यूतम् इति प्रसङ्गं ते प्रस्तुवन्ति।
रङ्गमञ्चे तद् यूट्यूब् मध्ये वयं द्रष्टुं शक्नुमः। एतादृशानि बहूनि कार्याणि अद्यत्वे संस्कृतज्ञैः क्रियमाणानि सन्ति। अतः संस्कृतसप्ताहसमये एषः संस्कृतसप्ताहः बहु अद्भुतरूपेण बहु उत्साहेन आचर्यमाणः अस्ति। तदनन्तरमपि अग्रिमवर्षस्य संस्कृतसप्ताहपर्यन्तमपि कर्तुम् अनेकानि कार्याणि अत्र दर्शितानि सन्ति, अत्र उक्तानि च सन्ति। एतानि सर्वाणि कार्याणि संस्कृतस्य पोषकानि भवन्ति। एतेन संस्कृतं कदापि मृतभाषा न भविष्यति इति स्पष्टम्। अत्र संस्कृतभारती शङ्करपुरभागेन अपि पाकप्रवीणस्पर्धा, विविध अन्त्याक्षरी स्पर्धा एतादृशम् आयोज्य जनानां मध्ये संस्कृतं यथा गच्छेत् तथा कुर्वन्तः सन्ति इति ते अपि अत्र अभिनन्दनार्हाः, सर्वे अपि अभिनन्दनार्हाः। एवम् अत्र आगत्य कतिचन वाक्यानि वक्तुं मम कृते अवसरं दत्तवद्भ्यः संस्कृतभारती शङ्करपुरभागजनेभ्यः अपि धन्यवादान् समर्पयामि। एवमेव आरम्भे किञ्चित् अन्तर्जालसमस्या आसीत्, तदर्थं क्षमां याचे। एतादृश मीटिंग मध्ये अन्तर्जालसमस्या भवेदेव इति कश्चन नियमः अस्ति, सः नियमः अत्रापि पालितः इति अभवत्। चिन्ता नास्ति, तथापि अन्ते सम्यक्तया भवद्भिः श्रुतं मया च इतः उक्तम् इति चिन्तयामि। सर्वेभ्यः अपि पुनः धन्यवादान् विरमामि। धन्यवादाः। धन्यवादाः सूर्यमहोदय। अधुना लक्ष्मीनारायण बिडे महोदयं प्रार्थयामि धन्यवादं समर्पणं करोतु इति। सर्वेभ्यः नमस्कारः, शुभ सायङ्कालः। अस्मिन् संस्कृतदिनस्य शुभ अवसरे वयं सर्वे स्मः। शङ्करपुरभागस्य संस्कृतभारत्याः शङ्करपुरभागस्य संस्कृतसप्ताहाङ्गतया अद्य आयोजितः कार्यक्रमः आसीत्। संस्कृतदिने अस्माकं निवेदनं स्वीकृत्य आगताः श्रीमान् सूर्यमहोदयः बहुधा विचाराः अत्र उक्तवान्। कथं संस्कृतं कियत् सुन्दरम् अस्ति संस्कृते संस्कृतभाषा इति सर्वं सम्यक् रूपेण सुन्दर उदाहरणानि उक्त्वा अस्माकं सर्वे संस्कृत अनुरागिणां मोदितवान्। तस्मै संस्कृतभारती शङ्करपुरभागतः अहं धन्यवादान् समर्पयामि। अपि च अस्माकं मध्ये वृत्ता प्राध्यापिका अस्माकं शङ्करपुरभाग अध्यक्षा अपि अस्ति, तस्यै अहं धन्यवादान् समर्पयामि। अपि च सर्वे प्रत्यक्षरूपेण परोक्षरूपेण यावत् बृहत् कार्यक्रमम् आयोजिताः सर्वे संस्कृत अनुरागिणाम् अपि अहं धन्यवादान् समर्पयामि। हरि ओम्। शान्तिमन्त्रेण कार्यक्रमस्य मङ्गलं भवतु। शान्तिमन्त्रं। हरि ओम्। आनन्दमहोदय। हाँ महोदय, वदतु महोदय शान्तिमन्त्रम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। सर्वेभ्यः धन्यवादाः।